अरुण किरण जालै रंजिता शावकाशा विधृत जपवटीका पुस्तका भीतिहस्ता इतर करवराढ्या फुल्लकह्लार संस्था निवसतु हृदि बाला नित्य कल्याण रूपा वाणीं जपेद्यस्त्रिपुरे भवान्या बीजं निशीधे जडभावलीनः भवेत सगीर्वाण गुरोर्गरीयान् गिरीश पत्नी प्रभुतादितस्य वरप्रभयार्दितस्य कामेश्वरी त्र्यक्षरी कामराजं जपेद्दिनान्ते तव मन्त्रराजं वर्जपेद्रतान्ते रम्भापि जृम्भारि सभां विहाय भूमौ भजेत्तं कुलदीक्षितं च तार्तीयकं बीजमिदं जपेद्यस्त्रैलोक्यमातस्त्रिपुरे पुरस्तात् विधाय लीलां भुवने तथान्ते निरामयं ब्रह्मपदं प्रयाति धरा सद्मत्रिवृत्ताष्टपत्रषट्कोणनागरे बिन्दुपीठेऽर्चयेद्बालां योऽसौ प्रान्ते शिवो भवेत् इति मन्त्रमयं स्तवं पठेत् यस्त्रिपुरायानि शिवानि शावसानि स भवेद्भुवि सार्वभौममौलिस्त्रिदिवे शक्रसमानशौर्यलक्ष्मीः इतीदं देवि बालाया स्तोत्रं मन्त्रमयं परम् अदातव्यमभक्तेभ्यो गोपनीयं स्वयोनिवत् अरुणकिरणजालैरञ्जिता शावकाशा विधृतजपवटीका पुस्तका भीतिहस्ता इतरकरवराढ्या फुल्लकह्लारसंस्था निवसतु हृदि बाला नित्यकल्याणरूपा वाणीं जपेद्यस्त्रिपुरे भवान्या बीजं निशीधे जडभावलीनः भवेत सगीर्वाण गुरोर्गरीयान् गिरीश पत्नी प्रभुतादितस्य वरप्रभयार्दितस्य कामेश्वरी त्र्यक्षरी कामराजं जपेद्दिनान्ते तव मन्त्रराजं वर्जपेद्रतान्ते रम्भापि जृम्भारि सभां विहाय भूमौ भजेत्तं कुलदीक्षितं च तार्तीयकं बीजमिदं जपेद्यस्त्रैलोक्यमातस्त्रिपुरे पुरस्तात् विधाय लीलां भुवने तथान्ते निरामयं ब्रह्मपदं प्रयाति धरा सद्मत्रिवृत्ताष्टपत्रषट्कोणनागरे बिन्दुपीठेऽर्चयेद्बालां योऽसौ प्रान्ते शिवो भवेत् इति मन्त्रमयं स्तवं पठेत् यस्त्रिपुरायानि शिवानि शावसानि स भवेद्भुवि सार्वभौममौलिस्त्रिदिवे शक्रसमानशौर्यलक्ष्मीः इतीदं देवि बालाया स्तोत्रं मन्त्रमयं परम् अदातव्यमभक्तेभ्यो गोपनीयं स्वयोनिवत् अरुणकिरणजालैरञ्जिता शावकाशा विधृतजपवटीका पुस्तका भीतिहस्ता इतरकरवराढ्या फुल्लकह्लारसंस्था निवसतु हृदि बाला नित्यकल्याणरूपा वाणीं जपेद्यस्त्रिपुरे भवान्या बीजं निशीधे जडभावलीनः
भवेत स गीर्वाणगुरोर्गरीयान् गिरीशपत्नी प्रभुतादितस्य वर्प्रभयार्दितस्य कामेश्वरी त्र्यक्षरी कामराजं जपेद् दिनान्ते तव मन्त्रराजं वर्जपेद्रतान्ते रम्भापि जृम्भारि सभां विहाय भूमौ भजेत्तं कुलदीक्षितं च तार्तीयकं बीजमिदं जपेद्यस्त्रैलोक्यमातस्त्रिपुरे पुरस्तात् विधाय लीलां भुवने तथान्ते निरामयं ब्रह्मपदं प्रयाति धरा सद्मत्त्रिवृत्ताष्टपत्रषट्कोणनागरे बिन्दुपीठेऽर्चयेद्बालां योऽसौ प्रान्ते शिवो भवेत् इति मन्त्रमयं स्तवं पठेत् यस्त्रिपुरायानि शिवानिशावसाने स भवेद्भुवि सार्वभौममौलिस्त्रिदिवे शक्रसमानशौर्यलक्ष्मीः इतीदं देवि बालाया स्तोत्रं मन्त्रमयं परम् अदातव्यमभक्तेभ्यो गोपनीयं स्वयोनिवत् अरुणकिरणजालैरञ्जिता शावकाशा विधृतजपवटीका पुस्तका भीतिहस्ता इतरकरवराढ्या फुल्लकह्लारसंस्था निवसतु हृदि बाला नित्यकल्याणरूपा वाणीं जपेद्यस्त्रिपुरे भवान्या बीजं निषीधे जडभावलीनः भवेत स गीर्वाणगुरोर्गरीयान् गिरीशपत्नी प्रभुतादितस्य वर्प्रभयार्दितस्य कामेश्वरी त्र्यक्षरी कामराजं जपेद् दिनान्ते तव मन्त्रराजं वर्जपेद्रतान्ते रम्भापि जृम्भारि सभां विहाय भूमौ भजेत्तं कुलदीक्षितं च तार्तीयकं बीजमिदं जपेद्यस्त्रैलोक्यमातस्त्रिपुरे पुरस्तात् विधाय लीलां भुवने तथान्ते निरामयं ब्रह्मपदं प्रयाति धरा सद्मत्त्रिवृत्ताष्टपत्रषट्कोणनागरे बिन्दुपीठेऽर्चयेद्बालां योऽसौ प्रान्ते शिवो भवेत् इति मन्त्रमयं स्तवं पठेत् यस्त्रिपुरायानि शिवानिशावसाने स भवेद्भुवि सार्वभौममौलिस्त्रिदिवे शक्रसमानशौर्यलक्ष्मीः इतीदं देवि बालाया स्तोत्रं मन्त्रमयं परम् अदातव्यमभक्तेभ्यो गोपनीयं स्वयोनिवत् अरुणकिरणजालैरञ्जिता शावकाशा विधृतजपवटीका पुस्तका भीतिहस्ता इतरकरवराढ्या फुल्लकह्लारसंस्था निवसतु हृदि बाला नित्यकल्याणरूपा वाणीं जपेद्यस्त्रिपुरे भवान्या बीजं निषीधे जडभावलीनः भवेत स गीर्वाणगुरोर्गरीयान् गिरीशपत्नी प्रभुतादितस्य वर्प्रभयार्दितस्य कामेश्वरी त्र्यक्षरी कामराजं जपेद् दिनान्ते तव मन्त्रराजं वर्जपेद्रतान्ते रम्भापि जृम्भारि सभां विहाय भूमौ भजेत्तं कुलदीक्षितं च
तार्तीयकं बीजमिदं जपेद्यस्त्रैलोक्यमातस्त्रिपुरे पुरस्तात् विधाय लीलां भुवने तथान्ते निरामयं ब्रह्मपदं प्रयाति धरा सद्मत्त्रिवृत्ताष्टपत्रषट्कोणनागरे बिन्दुपीठेऽर्चयेद्बालां योऽसौ प्रान्ते शिवो भवेत् इति मन्त्रमयं स्तवं पठेत् यस्त्रिपुरायानि शिवानिशावसाने स भवेद्भुवि सार्वभौममौलिस्त्रिदिवे शक्रसमानशौर्यलक्ष्मीः इतीदं देवि बालाया स्तोत्रं मन्त्रमयं परम् अदातव्यमभक्तेभ्यो गोपनीयं स्वयोनिवत्